तृतीयोऽध्यायः प्रथमः पादः प्रत्ययः परश्च आद्युदात्तश्च अनुदात्तौ सुप्पितौ गुप्तिचिकिद्भ्यः सन् मान्बददांशान्भ्यो दीर्घश्चाभ्यासस्य धातोः कर्मणः समानकर्तृकादिच्छायां वा सुप आत्मनः क्यच् काम्यच्च उपमानादाचारे कर्तुः क्यङ्सलोपश्च वृषादिभ्यो भुव्यच्वेर्लोपश्च हलः लोहितादिराज्भ्यः क्यश् कष्टाय क्रमणे कर्मणो रोमन्थतपोभ्यां वर्तिचरोः बाष्पोष्मभ्यामुद्वमने शब्दवैरकलहाभ्रकण्वमेघेभ्यः करणे सुखादिभ्यः कर्तृवेदनायां नमो वरिवश्चित्रङ्गः क्यच् पुच्छभाण्डचीवराण्णिं मुण्डमिश्रश्लक्ष्णलवणव्रतवस्त्रहलकलकृततूस्तेभ्योऽणिच् धातोरेकाचो हलादेः क्रियासमभिहारेयं नित्यं कौटिल्ये गतौ लुपसदचर जप जभ दह दशक्रीभ्यो भावगर्हायां सत्यापपाशरूपवीणातूलश्लोकसेना लोमत्वच वर्मवर्णचूर्णचुरादिभ्योऽणिच् हेतुमति च कण्ड्वादिभ्यो यक् गुपुधूपविच्छिपणिपनिभ्य आयः ऋतेर्यं कमिर्णिं आयादय आर्धधातुके वा सनाद्यन्ता धातवः स्यतासील् सिप् बहुलं लेटि कास्प्रत्ययादाममन्त्रे लिटि इजादेश्च गुरुमतो नृच्छः दयायासश्च उषविदजाग्रिभ्योऽन्यतरस्यां भीह्रीभृहुवां श्लुवच्च क्रीञ्चानुप्रयुज्यते लिटि विदां कुर्वन्त्वित्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद्विदामक्रणितिच्छन्दसि श्लिलुङ्गे श्लिः सिच् शलैगुपधादनिटक्सः श्लिष आलिङ्गने नदृशः गणेश्रेद्रुसृभ्यः कर्तरि चङ् विभाषाध्यक्ष्योः गुपेश्छन्दसि नोनयति ध्वनयत्येलयत्यर्दयतिभ्यः अस्यति वक्तिख्यातिभ्यों लिपिसिजिह्वश्च आत्मनेपदेष्वन्यतरस्यां उषादिद्युताद्रिदितः परस्मैपदेषु सर्तिशास्त्यर्तिभ्यश्च इरितो वा ज्रीस्तम्भुं ब्रुचुं ब्लुचुग् ग्रुचुग् ग्लुचुग् ग्लुञ्चिष्विभ्यश्च क्रीं चिन्ते पदः दीपजनबुधपूरितायिप्यायिभ्योऽन्यतरस्याम् अचः कर्मकर्तरि दुहश्च न रुधः तपोनुतापे च चिण्भावकर्मणोः सार्वधातुके यक् कर्तरिषप् दिवादिभ्यश्चन् वा भ्राशभ्लाशभ्रमुक्रमुक्लमुत्रसित्रुटिलशः यशोनुपसर्गात् संयसश्च स्वादिभ्यश्नुः श्रुवः श्रिच अक्षोऽन्यतरस्यां तनूकरणे तक्षः तुदादिभ्यश्शः रुदादिभ्यश्नं तनादिकृभ्य उः धिन्वी कृण्व्यो रच क्रियादिभ्यश्न स्तम्भुस्तुम्भुस्कम्भुस्पुम्भुस्कुभ्यश्नुश्च हलश्नश्शानज्झौ छन्दसि शाय जपि यत्ययो बहुलं लिङ्ग्याशिष्यं कर्मवत् कर्मणा तुल्यक्रियः तपस्तपः कर्म कस्यैव न दुहः शृणुमां यक्षिणौ कुशिरजोः प्राचांश्यन् परस्मैपदं च धातोः तत्रोपपदं सप्तमीस्थं कृदतिं वासरूपो स्त्रियां कृत्याः तव्यत्तव्यानीयरः अचो यत् कोरदुपधात् शकिसहोश्च गदमदचरयमश्चानुपसर्गे अवद्यपण्यवर्याकर्ह्यपणितव्या निरोधेषु वह्यङ्करणम् अर्यस्वामि वैश्ययोः उपसर्या काल्या प्रजने अजर्यं संगतं वदः सुपिक्यप्च भुवो भावे हनस्त च एतिस्तु शास्वृद्रिजुषः क्यप् ऋदुपधात् चाक्लृपिचृतेः ईचखनः भियो संज्ञाया मृजिर्विभाषा राजसूय सूर्यमृषोद्य रुच्य कुप्यकृष्टपच्याव्यथ्याः भिद्योद्भ्यौ नदे पुष्यसिद्ध्यौ नक्षत्रे विपूय विनीय जित्यामुञ्जकल्कहलिषु प्रत्यपिभ्यां ग्रहेः पदास्वैरिबाह्यापक्ष्येषु च विभाषाकृवृषोः युग्यं च पत्रे अमावस्यदन्यतरस्यां छन्दसि निष्टर्क्य देवहूय प्रणीयोन्नीयोच्छिष्य मर्यस्तर्याध्वर्यखन्यखान्य देवयज्ञापृच्छ प्रतिशीव्य ब्रह्मवाद्य भाव्यस्ताव्योपचार्य प्रीडानि रिहलोर्ण्यत् ओरावश्यके आसोयु वपिरपि लपित्रपि चमश्च आनाय्यो नित्ये प्राणाय्यो सम्मतौ पाय्यसानाय्य निकाय्य धाय्या मानहविर्निवास सामिधेनीषु कृतौ कुण्डपाय्य सञ्चाय्यौ अग्नौ परिचाय्योपचाय्य समूह्याः चित्याग्निचित्ये च नुवल्त्रिचौ नन्दिग्रहिपचादिभ्योऽल्युनिन्यचः इगुपधज्ञाप्रीकिरः कः आतश्चोपसर्गे पाघ्राध्माधेर्त्रिषः शः अनुपसर्गाल्लिम्पविन्दधारिपारिवेद्युदेचि चेति साति साहिभ्यश्च ददाति दधात्योर्विभाषा ज्वलिति कसन्तेभ्योऽणः स्याद्व्यधाश्रु संस्रवतीर्णवसावहृलिह श्लिष श्वसश्च दुन्योरनुपसर्गे विभाषाग्रहः
गेहेकः शिल्पिनिष्वुन् कस्थकन् न्युच्च हश्च व्रीहिकालयोः श्रुश्रिल्वः समभिहारे वुन् आशिषि च द्वितीयः पादः कर्मण्यन् ह्वावामश्च आतोनुपसर्गेकः सुपिस्थः तुन्दशोकयोः परिमृजापनुदोः प्रेदाज्ञः समिख्यः गापोष्टाक् अरतेरनुद्यमनेच् वयसि च आङ्गिताच्छील्ये अर्हः स्तम्भकर्णयोरमिजपोः शमिधातोः संज्ञायाम् अधिकरणे शेतेः चरेष्टः भिक्षासेनादायेषु च पुरोग्रतोग्रेषु सर्तेः पूर्वे कर्तरि प्रियो हेतुताच्छील्यानुलोम्येषु दिवा विभानिशा प्रभा भास्करान्तानन्तादि बहुनान्दी किं लिपि लिपि बलि भक्ति कर्तृ चित्र क्षेत्र संख्या जंघा बाह्वहर्य तद्धनुर्रुष्यो कर्मणि भृतौ न शब्द श्लोक कलह गाथा वैर चाटु सूत्र मंत्र पदेषु स्तंभ शकृतोरिन् हरतेर्धृतिनाथयोः पशौ फले ग्रहिरात्मं भरिश्च छन्दसि वनसन रक्षिमथाम् एजेः खश् नासिकास्तनयोर्धुमाधेटोः नाडीमुष्ट्योश्च उदिकूले रुजिवहोः वहाभ्रे लिहः परिमाणे पचः मितनखे च विध्वरुषोस्तुदः असूर्यललाटयोर्दृशितपोः उग्रं पश्येरं मदपाणिन्धमाश्च प्रियवशे वदः खच् द्विषत्परयोस्तापे वाचि यमो व्रते पूः सर्वयोर्दारिसहोः सर्वकूलाभ्यकरीशेषु कषः मेघर्त्यभयेषु क्रियः क्षेमप्रियमद्रेण च आशिते भुवः करणभावयोः संज्ञायां भृत्री वृजिधारिसहितपिदमः गमश्च अन्तात्यन्ताद्वदूरपार सर्वानन्ते षुडः आशिषिहनः अपि क्लेशतमसोः कुमारशीर्षयोर्निनिः लक्षणे जायापत्योष्टक् अमनुष्यकर्तृके च शक्तौ हस्तिकपाटयोः पाणिघटाडघौ शिल्पिनी आढ्यसुभगस्थूलपलितनग्नान्धप्रियेषु च्यर्थेष्वच्चौ प्रियः करणेभ्योन् कर्तरि भुव खिष्णुच्कुकञौ स्पृशोनुदकेक्विन् ऋत्विग्दध्रिक्स्रग्दिपुष्णिगञ्चु युजिकृञ्चाञ्च यदादिषु दृशो नालोचने कैच सत्सु द्विषद्रुह दुह युज विदभिदच्छिद जीनी राजामुपसर्गे विक्विप् भजोन्विः छन्दसि सह वहश्च कव्यपुरीश पुरीष्ये शून्योट् हव्येनन्तः पादं जनसनखनक्रमगमो विट् अदो नन्ने क्रव्ये च दुहः कब्घश्च मन्त्रे श्वेतवहोक्तशस्प्रोडाशोन्विन् अवेयजः विजुपेच्छन्दसि आतो मनिप्वनिपश्च अन्येभ्योऽपि दृश्यन्ते पिप्च स्थः कच सुप्यजातो निनिस्ताच्छील्ये कर्तुर्युपमाने व्रते बहुलमाभीक्ष्ण्ये मनः आत्ममाने खश्च भूते करणे यजः कर्मणि हनः ब्रह्मभ्रूणवृत्रेषु बहुलं छन्दसि सुकर्म पापमन्त्रपुण्येषु क्रियः सोमे सुयः अग्नौ चेः कर्मण्यज्ञाख्यायां कर्मणीनि विक्रियः दृशेः क्वनिप् राजनियुधि क्रियः सहे च सप्तम्यां जनिर्डः पंचम्यां जातौ उपसर्गे च संज्ञायाम् अनौ कर्मणि अन्येष्वपि दृश्यते निष्ठा सुयजोर्ग्मनिप् जीर्यते रत्रिन् छन्दसि लिट् लिटः कानज्वा वसुश्च भाषायां सदवसश्रुवः उपेयी वाननाश्वाननूचानश्च लुङ् अनद्यतने लङ् अभिज्ञावचने लृट् न यदि विभाषा साकाङ्क्षे परोक्षे लिट् अशश्वतोर्लङ् च प्रश्ने चासन्नकाले लट्स्मे अपरोक्षे च ननौ पृष्ठप्रतिवचने नन्वोर्विभाषा पुरिलुङ् चास्मे वर्तमाने लट् लटः सदृशान चावप्रथमा समानाधिकरणे संबोधने च लक्षणहेत्वोः क्रियायाः तौ सत् पुङ्गजोः शानन् ताच्छील्यवयोवचनशक्तिषु चानश् इङ्घार्योः शत्रकृच्छ्रिणे द्विषोमित्रे सुयो यज्ञसंयोगे अर्हः प्रशंसायाम् आक्वेस्तच्छील तद्धर्म तत्साधुकारिषु त्रिन् अलङ्क्री निराक्री प्रजनोत्पचोत्पतोन्मदरुच्य पत्रपवृतुवृधु सहचर इष्णुच् णिश्छन्दसि भुवश्च ग्लाजिस्थश्च स्नुः त्रसि गृधिधृषिक्षिपेः क्नुः शमित्यष्टाभ्यो घिनुन् सम्पृचानुरुधाङ्ग्यमाङ्ग्यस परिसृसंसृज परिदेवि संच्वर परिक्षिप परिरट परिवद परिदः परिमुह दुषद्विषद्रुह दुह युजा क्रीड विविचत्य जरज भजाति चरापचरामुषाभ्याहनश्च वौकशलसकत्थस्रम्भः अपेचलशः प्रेलपश्रीद्रुमथवदवसः निन्दहिंसक्लिशखाद विनाश परिक्षिप परिरट परिवादि व्याभाषा सूयो वै देवि कृशोश्चोपसर्गे चलन शब्दार्थाद कर्मकाद्युच् अनुदात्ते तुश्च ह्लादेः जुचङ्क्रम्य तन्त्रम्य श्रीगृधि ज्वल शुचलशपतपदः क्रुधमण्डार्थेभ्यश्च
नयः सुदधिपदीक्षश्च लशपतपदस्था भूवृषहनकमगमश्रीभ्यमुकै जल्पभिक्षकुट्टलुण्टवृङ्गः शाकन् प्रजोरिणिः जिदृक्षिविष्णृण्वमाव्यथाभ्यमपरिभूप्रसूभ्यश्च स्पृहिगृहिपतिदयनिद्रा तन्द्रा श्रद्धाभ्य आलोच्दाधेर्षिक्षदसदोरुः श्रीगस्यदःमरच् भञ्जभासमिदो घुरच् विधिभिदिच्छिदेः कुरच् इण्णश्जी सर्तेभ्यः क्वरप् गत्वरश्च जागरूकः यजपदशां यङः नमिकम्पिस्म्यजसकमहिंसदीपोरः सनाशंस भिक्षुः विन्दुरिच्छुः याच्छन्दसि आद्रिगमः न जनः किकिनौ लिट्च स्वपितृशोर्नजिं श्रीवन्द्योरारुः भियः कृक्लुकनौ स्थेश भास पिसकसो व्रज यश्च यङः भ्राज भास दुर्विद्युतोर्जि प्रियजोग्रावस्तुवक्वे अन्येभ्योऽपि दृश्यते भुवः संज्ञान्तरयोः विप्रसंह्योर्ध्वसंज्ञायां धः कर्मनिष्ठन् दाम्ने शसयुजस्तुतुदसिसि च मिह पतदशनः करणे अलसूकरयोः पुवः अर्तिलूधूसुखनसहचर इत्रः पुवः संज्ञायां कर्तरि चर्षिदेवतयोः ईतक्तः मतिबुद्धिपूजार्थेभ्यश्च तृतीयः पादः पुनादयो बहुलं भूतेऽपि दृश्यन्ते भविष्यति गम्यादयः यावत् पुराणिपातयोर्लट् विभाषा कदा कर्ह्योः निवृत्ते लिप्सायां लिप्स्यमानसिद्धौ च लोडर्थलक्षणे च लिङ्चोर्ध्वमौहूर्तिके तुमुन्वलौ क्रियायां क्रियार्थायां भाववचनाश्च अण्कर्मणि च लृट्शेषे च लृटः सद्वा अनद्यते नेलोट् पदरुज विषस्पृशोघै श्रीस्थिरे भावे अकर्तरि च कारके संज्ञायां परिमाणाख्यायां सर्वेभ्यः इंगश्च उपसर्गे रुवः समियुद्रुदुवः श्रेणीभुवोनुपसर्गे वौक्षुष्ट्रुवः अबोधोर्नियः प्रेदुस्तुस्रुवः निरभ्योः बुल्वोः पुण्योर्ग्रहः त्रिधान्ये यज्ञे समिस्तुवः प्रेस्त्रो यज्ञे प्रथने वावशब्दे छन्दो नाम्नि च उदिग्रहः समिमुष्टौ परिण्योर्नीणोर्द्यूताभ्रेषयोः परावनुपात्यय इणः युपयोः शेतेः पर्याये हस्तादाने चेरस्तेये निवासचिति शरीरोपसमाधानेष्वादिश्चकः संघे चानौत्तराधर्ये कर्म व्यतिहारेण स्त्रियाम् अभिविधौ भाव इनुन् आक्रोशे वन्योर्ग्रहः प्रेलिप्सायां परौ यज्ञे नो वृधान्ये उदिष्टयति यौतिपूद्रुवः विभाषाङ्गिर्प्लुवोः अविग्रहो वर्षप्रतिबन्धे प्रेवणिजां रश्मौ च वृणोतिराच्छादने परौ भुवौ वज्ञाने एरच् त्रिदोरप् ग्रहविद्रिनिश्चिगमश्च उपसर्गेदः नौण च व्यधजपोरनुपसर्गे स्वनः सोर्वा यमः समुपनिविषु च नौ गदनदपठस्वनः पुणो वीणायां च नित्यं पणः परिमाणे मदोनुपसर्गे प्रमदसम्मदौ हर्षे समुदो रजः पशुषु अक्षे शुक्लः प्रजने सप्तेः वः सम्प्रसारणं च न्यभ्युपविशु आङ्गयुद्धे निपानमाहावः भावेनुपसर्गस्य मनश्च वधः मूर्तौ घनः अन्तर्घनो देशे अगारैकदेशे प्रगणः प्रघाणश्च उद्घनोद्याधानम् अपघनोऽङ्गं करणेयो विदृशु स्तम्भे कच परौघः उपघ्न आश्रये सङ्घोद्घौ गणप्रशंसयोः निघो निमितं वितः त्रिः त्वितोत्थुज यजयाचयत विच्छप्रच्छरक्षोणं स्वपोनन् उपसर्गे घुह्तिः कर्मण्यधिकरणे च स्त्रियां तिन् स्थागापाचो भावे मन्त्रे विशेषपचमनविद भूवीरा उदात्तः ऊति यूति जूति साति हेति कीर्तयश्च व्रज यजुर्भावेक्यं संज्ञायां समज निषद निपत मनविद श्रीणः क्रियः शच इच्छा अप्रत्यया गुरोश्च हलः सिद्धादिभ्यों चिन्ति पूजि कथिकुम्भिचर्चश्च आतश्चोपसर्गे न्यासश्रन्थो यज् रोगाख्यायां नुल्बहुलं संज्ञायां विभाषाख्यान परिप्रश्नयोरीञ्च पर्यायार्हर्णोत्पत्तिषुण्वज् आक्रोशेन ञनिः प्रत्ययुटो बहुलं नपुंसके भाविक्तः युक् च कर्मणि च येन संस्पर्शात् कर्तुश्शरीरसुखं करणाधिकरणयोश्च पुंसि संज्ञायां घः प्रायेण गोचर संचर वह व्रज विजापणनिगमाश्च अवेत्रीस्त्रोर्घै हलश्च अध्याय न्यायोद्यावसंहाराश्च उदङ्कोनुदके जालमानायः खनोघच इषद्दुःसुषुकृच्छ्राकृच्छ्रार्थेषु खल् कर्तृकर्मणोश्च भूप्रियोः आतोयुच् छन्दसि गत्यर्थेभ्यः अन्येभ्योऽपि दृश्यते वर्तमानसामीप्ये वर्तमानवद्वा आशंसायां भूतवच्च क्षिप्रवचने लृट् आशंसावचने लिङ् नानद्यतनवत् क्रियाप्रबन्धसामीप्ययोः भविष्यति मर्यादावचने वरस्मिन् कालविभागे चानहोरात्राणां
परस्मिन् विभाषा लिङ् निमित्ते लृङ् क्रियातिपत्तौ भूते च गोताप्योः गर्हायां लडपिजात्वोः विभाषा कथमि लिङ् च किं वृत्ते लिङ् वृटौ अनवकृप्तमर्षयोर किं वृत्तेऽपि किं किलास्त्यर्थेषु लृट् जातु यदोर्लिङ् यच्च यत्रयोः गर्हायां च चित्रीकरणे च शेषे लृड यदौ उताप्योः समर्थयोर्लिङ् कामप्रवेदने कच्चिति संभावने लमिति चेत् सिद्धा प्रयोगे विभाषा धातौ संभावनवचने यदि हेतु हेतुमतोर्लिङ् इच्छार्थेषु लिङ् लोटौ समानकर्तृकेषु तुमुन् लिङ् च इच्छार्थेभ्यो विभाषा वर्तमाने विधिनिमन्त्रणामन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ् लोट् च प्रेषातिसर्गप्राप्तकालेषु कृत्याश्च लिङ् चोर्ध्वमौहूर्तिके स्मे लोट् अधिष्ठे च कालसमयवेलासु तुमुन् लिङ् यदि अर्हे कृत्य त्रिचश्च आवश्यकादमर्ण्ययोर्निनिः कृत्याश्च शकिलिङ् च आशिषलिङ् लोटौ तिच्क्तौ च संज्ञायां माङ्गिलुङ् स्मोत्तरे लङ् च चतुर्थः पादः धातु सम्बन्धे प्रत्ययाः क्रियासमभिहारे लोट् लोटो हिस्वौ वाचकध्वमोः समुच्चयेऽन्यतरस्यां यथा विध्यनुप्रयोगः पूर्वस्मिन् समुच्चये सामान्यवचनस्य छन्दसि लुङ् लङ् लिटः लिङ्गर्थे लेट् उपसंवादाशङ्कयोश्च तुमर्थे सेसेन सेसेन् सेकसेनध्ये अध्येन् कध्ये कध्येन् शध्ये शध्येन् तवै तवेन् तवेनः प्रये रोहिष्ये अव्यथिष्ये दृशे विख्ये च शकेणमुल्कमुलौ ईश्वरेतोऽसुन् कसुनौ तृतीयार्थे तवैकेन्यन्यत्वनः अवचक्षे च भावलक्षणे स्थेन क्रियवदिचरि हुतमिजनिभ्यस्तोऽसुन् सृपितृदोः कसुन् अलङ्घल्वोः प्रतिषेधयोः प्राचान्त्वा उदीचा माङ्गो वितीहारे परावरयोगे च समानकर्तृकयोः पूर्वकाले आभीक्ष्ण्येण मुल् च न यद्यनाकाङ्क्षे विभाषाग्रे प्रथमपूर्वेषु कर्मण्याक्रोशे क्रियः खमुञ् स्वादुमेणमुल् अन्यथैवं कथमित्थंसु सिद्धा प्रयोगश्चेत् यथा तथयोरसूया प्रतिवचने कर्मणि दृशिविदोः साकल्ये यावत् विन्दजीवोः चर्मोदरयोः पूरे वर्षप्रमाण ऊलो पश्चास्यान्यतरस्यां चेलेक्नोपेः निमूलसमूलयोः कषः शुष्कचूर्णरूक्षेषु मिषः समूलाकृतजीवेषु हन्त्रिग्रहः करणे हनः स्नेहने पिशः हस्ते वर्तिग्रहोः स्वे पुषः अधिकरणे बन्धः संज्ञायां कर्त्रोर्जीवपुरुषयोर्नशिभोः ऊर्ध्वेषु शिपूरोः उपमाने कर्मणि च कषादिषु यथा विध्यनुप्रयोगः उपदंशस्तृतीयायां हिंसार्थानां च समानकर्मकाणां सप्तम्यां चोपपीडरुधकर्षः समासप्तौ प्रमाणे च अपादाने परीप्सायां द्वितीयायां च स्वाङ्गे ध्रुवे परिक्लिश्यमाने च विषिपतिपदि स्कन्दां व्याप्यमाना सेव्यमानयोः अस्य तित्रिशोः क्रियान्तरे कालेषु नाम्यादिशि ग्रहोः अव्यये यथाभिप्रेताख्याने क्रियः क्वाणमुलौ तिर्यच्यपवर्गे स्वाङ्गे तस्प्रत्यये कृभ्वोः नाधार्थप्रत्यये च्व्यर्थे तूष्णीमि भुवः अन्वच्यानुलोम्ये शकदृशज्ञाग्लाघटरभलभक्रमसहार्हास्त्यर्थेषु तुमुन् पर्याप्तिवचनेषु फलमर्थेषु कर्तरिकृत् भव्यगेयप्रवचनीयोपस्थानीयजन्याप्लाव्यापात्या वा लः कर्मणि च भावे चाकर्मकेभ्यः तयोरेव कृत्यक्तखलर्थाः आदिकर्मणि तः कर्तरि च गत्यर्था कर्मकश्क्लशिशींस्थासवसजनरुहचीर्यतिभ्यश्च दाशगुघ्नौ सम्प्रदाने भीमादयोपादाने ताभ्यामन्यत्रोणादयः तोधिकरणे च ध्रव्यगतिप्रत्यवसानार्थेभ्यः लस्य तिप्तस्जे सिद्धस्थामिवस्मस्तातां जथा साथां ध्वमिड्वहि महिं इत आत्मने पदानां टेरे फासस्से इटस्तजयोरेशिरेत् परस्मैपदानां नलतुसु स्थलतुस णल्वमाः विदो लटो वा ब्रुवः पञ्चानामादित आहो ब्रुवः लोटो लङ्गवत् एरुः सेर्ह्यपिच्च वाच्छन्दसि मेर्निः आमेतः सवाभ्यां वामौ आडुत्तमस्य पिच्च एत ऐ लेटो डाटौ आत ऐ वैतोऽन्यत्र इतश्च लोपः परस्मैपदेषु स उत्तमस्य नित्यङ्गितः इतश्च तस्थस्थमिपां तां तं तामः लिङ्गः सीयोट् यासुट् परस्मैपदेषु दातोङ्गिच्च किदाशशि झस्यनन् किटोत् सुट्तिथोः जेर्जुस् सिजभ्यस्तविधिभ्यश्च आतः लङ्गः शाकटायनस्यैव विशश्च तिङ्क्षित् सार्वधातुकम् आर्धधातुकं शेषः लिट् च लिङ्गाशशि छन्दस्युभयथा इति तृतीयोऽध्यायः।